सुवर्णबिंदु रक्षोभ्य सर्वभागीश्वरेश्वरः महारुदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृतांशो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजित् शत्रुतापनः न्यग्रदोदुम्बरोऽश्वत्थश्चाणुरन्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनुगोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत् पुरुषस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्थ्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्हः प्रियकृत् प्रीतिवर्धनः विहाय सद्गतिर्ज्योतिः सुरुचिर्हुद्भुक् विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनंतो हुद्भुक्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्ण सदामर्षि लोकाधिष्ठानमद्भुतः सनत् सनातनतमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौन्द्रः कुण्डली चक्री विक्रमूर्जित शासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरप्पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वितभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पः सप्रजागरः ऊर्ध्वगः सत्पथाचार प्राणद प्रणवप्पणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः भूर्भुवस्वस्तरुस्तार सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्यम् अन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नन्दनः स्रष्टा क्षितिशः पापनाशनः शङ्खबृन्नन्दकी चक्री शारङ्ग धन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः शङ्खबृन्नन्दकी चक्री शारङ्ग धन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ओम नमः इति। जय श्री कृष्ण। जय श्री कृष्ण। पद्माताई सावंत नाही आहेत का? अनिताताई पवार, अनिताताई पवार अनम्यूट रिक्वेस्ट घेताय? हो दादा. ताई हा ताई कॅमेरा पण ऑन करताय? एक मिनिट. सुरू करू? हो. जय श्री कृष्ण. जय श्री कृष्ण ताई. ओम विष्णु विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषस्तापि क्षेत्रज्ञोऽक्षर एव च योगो योगविदानीता प्रधानपुरुषेश्वरः नरसेव वपु श्रीमान् केशवपुरुषोत्तमः सर्वशिवस्थाणुर्भूतादिर्विधिरव्ययः सम्भो भावनो भर्ता प्रभुरीश्वरः स्वयंभू शम्भुरादित्यपुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः
अप्रमेयो ऋषिकेश पद्मनाभो वरप्रभु विश्वकर्मा मनुस्त्वष्टा सविरो ध्रुवः अग्राह शाश्वत कृष्णो लोहितास प्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो जेतश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विशरेता प्रजा भवः अह संवत्सरो व्याल प्रत्यय सर्वदर्शनः अज सर्वेश्वर सिद्ध सिद्धि सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोग विनिःसृतः वसुर्वसुमना सत्य समात्मा संमितः समः अमोघ पुण्डरीकाक्षो वृषगर्मा वृषाकृतिः रुद्रो बहुशिरा बभुर्विश्वयोनिस्तुतिश्रवाः अमृतशाश्वतस्थाणुर्वरारोगो महातपाः सर्वतः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृता कृतः चतुरात्मा चतुर्विंग चतुर्दष्ट्र चतुर्भुजा विष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनगो विजयो जयिता विश्वयो पुनर्वसु उपेन्द्रो वामणप्रांशुरमोघ सुचिरूर्जितः अतीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो मोसाओ महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादिति अनिर्देशवपु श्रीमणमेयात्मा महादृदु महेश्वासो महीभर्ता श्रीनिवास सताङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदापतिः मरीचिर्दमनो हंस सुपर्णो भुजगोत्तमः हिरण्यनाभस्तुतपः पद्मनाभ प्रजापति अमृत सर्वदृक्सिंह सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनशास्ता विश्रुतात्मा सुरार्यः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्रग्विवाचस्पतिरुदारदीः अग्रनीर्गामणि श्रीमान् न्यायो नेता सहस्रमूर्धा विश्वात्मा सहस्रास्य सहस्रपा आवर्तनोऽवृत्तात्मा संवृत सम्प्रमर्दनः अह संवर्तको वह्निरनितो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृत साधुर्जः नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्ट शिष्टकृत्सुषि सिद्धार्थ सत्सिद्ध संकल्प सिद्धिद सिद्धि साधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषो दरः वरदनो वरदमानुष्य विविक्त श्रुति सागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपशिपिविष्टप्रकाशनः ओजस्तेजो द्युतिधर प्रकाशात्मा प्रतापिनः रुद्धस्पष्टाक्षरो मन्त्रचन्द्रांशुर्भास्करद्युतिः अमृताशूधो भानुशतबिन्दुसुरेश्वरः औषधे जगतस्तेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवन पावनो नलः कामः कामकृत्कान्त कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टे स शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विषबाहुर्महीधरः अच्युत प्रतित प्राणदो वासवानुजः अपानिधिरधिष्ठानम् अप्रमत्त प्रतिष्ठितः स्कन्दधरो धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारणस्तारशूरशौरिजनेश्वरः अनुकूलशतावर्त पद्मी पद्मनिवेशनः
पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत् महर्दिवृद्धो वृद्धात्मा महाक्षो गरुडध्वजा अतुलशरभो भीमसमयज्ञो हवीरहरि सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जया विक्षरो रोहितो मार्गो हेतुर्दामोदरस्वः महीधरो महाभागो वेगवाणमितार्चनः उद्भव शोभनो देव श्रीगर्भपरमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थान संस्थान स्थाणदोद्रः परधि परम स्पष्ट तुष्ट पुष्ट शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुष प्राणद प्रणवः ऋतुः हिरण्यगर्भ शत्रुघ्नो व्यापतो वायुर्दोक्षजः ऋतुः सुदर्शनकाल परमेष्टि परिग्रह उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्थाणुं प्रमाणं बीजमौल्यम् अर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णसविष्टो भूर्धर्मयूपो महामतः नक्षत्रनेमि नक्षत्री समशानसमीहनः यज्ञ इजो महेजस्य क्रतुस्तत्रं ततां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानोत्तमम् सुव्रत सुमुख सूक्ष्म सुघोष सुखदस्तुर मनोहरोदितक्रोधो वीरबाहुर्विदारणः स्वापन सौशो व्यापी नैकात्मानैककर्मकृत् वत्सरो वत्सलो वस्ति रत्नगर्भो धनेश्वर धर्मकृद्धर्मी तदक्षरमक्षरम् अविज्ञाता सहस्रांशुविधाता कृतलक्षणः गभस्तिनेन सत्त्वस्तसेवो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभूतभोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपः सोम कुरु सत्तमः विनयो जय सत्यसन्धो दासार सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मृतविक्रमः अम्भो निरिरनन्तात्मा महोदधिशयोऽन्ततः अजो महारस्वाभाव्युदितमित्रप्रमोदिनः आनन्दो नन्दनो नन्द सतधर्मात्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनी पतिः नृपदश्रीदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्द सुषेण कनकाङ्गदि गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः वेदास्वाङ्गोदितकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षपुष्कराक्षो महामनाः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुदन्वाखण्ड परशुदारुणोद्रविनक्तः दिविस्फुः सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामासामगसाम निर्वाणं देशजं दिशत् सन्न्यासकृशमशान्तो निष्ठा शान्तिपरायण शुभाङ्ग शान्तिदस्रष्टा कुमुदकुवलेशया भूहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्तेन वृत्तात्मा संक्षेप्ता क्षेमकृत्सिवा श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतां विरः श्रीरश्रीस श्रीनिवास श्रीनिधि श्रीविभाविन श्रीधर श्रीकर श्रेय श्रीमाल्लोकत्रयाश्रयः स्वच्छसवङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सतीर्तिचिन्न संशयः उदीर्ण सर्वतश्चक्षुरनीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिस्मानभृतकुम्भो विशुधात्मा विशोदिनः अनिरुद्धो प्रतिरत प्रद्युम्नो विधिविक्रमः कालनेमिनिहावीरशौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवकेशिया हरिः कामदेव कामपाल कामीकान्तकृतागमः अनिर्देशवपुर्विष्णुर्वीरोऽनन्तो धनञ्जय ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः
महाक्रमो महाकर्मा महातेजामहोरगः महाक्रतुर्महायज्वा महायज्ञो महाहवि सव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारण प्रियः पूर्णपूरिता पुण्यपुण्यकीर्तिरणामया मनोजतीर्थकरो वसुरेथ वसुप्रदो वासुदेव वसुर्वसुमना हवि सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवास सुयामुनाः भूतावसतो वासुदेव सर्वास्मयो निलः दर्पः दर्पदो दृष्टो दुर्धरो धातराजितः विश्वमूर्तिर्महामूर्तिदीतमूर्तिरमूर्तिमत् अनेकमूर्तिरव्यक्तशतमूर्तिशताननः एकोनैकसहभक्तिं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधो भक्तवत्सलः सुवर्णवर्णहेमाङ्गोवराङ्गचन्द्रावधि वीरः विषमशून्यो दृताशीरचलच्चलः अमनिमाडदो मान्यो लोकस्वामी त्रिलोकदु सुमेधा मेधसो धन्य सतमेधाधरा तेजो वृषोजितिधर सर्वशस्त्रं प्रग्रहो निग्रहो विग्रहो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्वीर चतुर्गतिः चतुरात्मा चतुर्भाग चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरितिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारिङ्ग सुसन्तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुन्दर सुन्दो रचनावसुलोचनः अर्को वादसन शृङ्गी जयन्त सर्वविजयी सुवर्णबिम्बप्रक्षोभ्य सर्वकागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुदकुन्दर कुन्द पर्जन्य पावनो निलः अमृताशोऽमृतवपु सर्वज्ञ सर्वतो मुखः सुलभ सुव्रत सिद्ध शत्रुचिच्छत्रुतात्मनः नेग्रोधो दुम्भरो श्वत्थानूरान्द्रनिषूदिनः सहस्राक्षि सप्तजीव सप्तैधा सप्तवाहनः अमूर्तिरनो चिन्त्यो भयनाशनः अणुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो मान् अधृतस्वधृतस्वास्य प्राङ्गांशो वंशवर्धनः भारकृत्पतितो योगी योगीश सर्वकामदः आश्रमश्रमणश्याम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमहिता दमः अपराजित सर्वसहो नियन्ता भीमो यमः सत्त्ववान् सात्विक सत्य सत्यधर्मपरायणः अभिप्राय प्रियार्हो प्रियकृत्रीति वर्धनः विहाय सगतिर्ज्योति सुरुचिर्वृत विभुः रविर्विरोचन सूर्य सविता रविलोचनः अनन्तहुत भोक्ता सुखदो नैकजोग्रजः अनिर्विण्ण सदामर्षि लोकाधिष्ठानमद्भुतः सनातन कपिलकपिरप्ययः स्वस्ति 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 दक्षिणः अरौद्र कुण्डली शक्ति विक्रमयूर्जित शासनः शब्दातिक शब्द सशिखी अशर्वरीकरः अक्रूर पेशलो दक्षो दक्षिण समिरावरः विद्वत्तमो वीतभय पुण्य श्रवण कीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुष्वफलाशिनः वीरः रक्षण सन्तो जीवन पर्यवस्थितः अनन्तरूपोऽनन्त श्रीपितमन्युर्भयापः चतुरस्रो गभीरात्मा दिशो व्यादिशो दिशा अनादिर्भूर्भो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः अधारणीयो धाता पुष्पहास प्रजागरः ऊर्ध्वगस्तत्पथाचार प्राणद प्रणवः प्रणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युसरातिगा भूर्भुवस्वतरुस्तारः प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहन यज्ञभृत् यज्ञकृत् यज्ञि यज्ञभुक् यज्ञसाधिनः यज्ञान्तकृत् यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिस्वैजातो वैखानसामगायनः देवकी नन्दन स्रष्टा सितीश पापनाशिनः
शङ्खबृन्नन्दकी चक्री शारङ्गधन्वा गदाधरः तथाङ्गपाणि रक्षोभ्य सर्वप्रहरणायुधः शङ्खबृन्नन्दकी चक्री शारङ्गधन्वा गदाधरः तथाङ्गपाणि रक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुधो नमैति। ओम विष्णु वषट्कारो भूत भव्य भवत् प्रभुः भूतकृत् भूतभूद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमां गतिः अव्यय पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योग विधान्येता प्रधान पुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्तानुर्भूतादिर्निधिरव्ययः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्टस्तविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्त्रिकुग्धामं पवित्रं मङ्गलं परम् ईशानः प्राणतः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहं संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः स्थितः सिद्धिः सर्वादिरच्युतः वृषाकपीरमेयात्मा सर्वयोगविनिसृतः वसुर्वसुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिःशुचिश्रवः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविद्व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृतान्तकृतः चतुरात्मा चतुर्व्यूहश्चतुर्द्रष्टांश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघः शुचिरुर्जितः अतीन्द्रः सर्गः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृधृ महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरिचिर्दमनो सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मरशनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधिः अग्रणिर्ग्रामरिः श्रीमान् न्यायो नेता समीरणः
सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहं संवत्करो वह्निरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जहर्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टप्रकाशनः ओजस्तेजोदितिधर प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृताशुद्भवो भानुः सुरेश्वरः औषधै जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभुवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृतयुगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रतितप्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानम् अप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दधरो धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारशूरः शौरिजनेश्वरः अनुकूलश्च तावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्दिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शर्भो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवान् मिताशनः उद्भवक्षोभणो देवः श्रीगर्भः परमेश्वरः करणङ्कार्यं कर्ता विकर्ता गहनोऽर्थः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्दति परं स्पष्ट तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भश्चतुर्घ्नो व्याप्तो वायुरथोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विन्नस्तविष्टो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्रिक्षमक्षामः समीहनः यज्ञयुज्यो महेजश्च क्रतुं सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः
धर्मकृद्धर्मी सदसत्क्षरमक्षर अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिस्तत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृत्पुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमः पुरुजित् पुरुषत्तमः विनयो जयः सत्यसन्धो दाशार्ह सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयन्तकः अजो महारस्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदासाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुद्धारुणद्रविणप्रदः दिवि स्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामासामगः साम निर्वाणं भेषजं भिषक् सन्न्यासपृच्छमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमालोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वतः चक्षुर्गणेशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो मितविक्रमः कालनेमि निहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामिकान्तः कृतागमः अनिर्देश्य वपुर्विष्णु वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतु महायज्मा महावीमा स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपुरीता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूता वासु वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिर्शताननः एकोनैकः स वः
किं यत्तत्पद्मनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो धृताशीरश्चलच्चलः अमानिमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोदितिधरः सर्वशस्त्रमृताङ्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरितिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्नलाभः सुलोचनः अर्को वाजनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दनः कुन्दः पर्जन्यः पावनो नीलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः